कृष्णवर्णान्तु वाराहीम् महिषस्थाम् महोदरीम् वरदाम् दण्डिनीम् खड्गम् बिभ्रतीम् दक्षिणे करे खेटपात्राभयान् वामे सूकरास्याम् भजाम्यहम् नमोऽस्तु देवि वाराही जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये जयक्रोडास्तु वाराहि देवि त्वां च नमाम्यहं वाराही विश्वेशी मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी स्वभक् हि सर्वेषां सर्वकामप्रदे नमः बाह्वा स्तम्भकरी वन्दे चित्तस्तम्भिनिते नमः चक्षुस्तम्भिनि त्वां मुक्षस्तम्भिनि नमो नमः जगत्स्तम्भिनि वन्दे त्वां जिह्वास्तम्भनकारिणीं स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं शीघ्रं वस्यञ्च कुरुते योगने वाचात्मके नमः तचतुष्टयरूपे त्वां शरणं सर्वदा भजे होमात्मके फट्रूपेण जयाद्यानके शिवें देहि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं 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 नमो नमः किं दुष्करं त्वयि मनोविषयं गतायाम् किं दुर्लभं त्वयि विधानवदर्चितायाम् किम् दुष्करम् त्वयि प्रकृत्स्रुतिमागतायाम् किं दुर्जयम् त्वयि